హరి ఓం. రెండో దశకం. సూర్యస్పర్దికిరీటమూర్ధతిలకా ప్రోద్భాసి పాలాంతరం కారుణ్యాకులనేత్రమాద్రహసితోల్లాసం సునాసాపుటం గండోద్యన్మకరాభకుండలయుగం కంఠోజ్వలత్కౌస్తుభం त्वद्रूपं वनमाल्यहारपटला श्रीवत्सदीप्रं भजे। केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्किता श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारिपङ्केरुहां काञ्चित् काञ्चनकाञ्चिलाञ्चितलसत् पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्चिदं यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाचर्यतोऽपि आचर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो। तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्या बत कष्टमच्युत विभो त्वद्रूपमानोज्ञका प्रेमस्थैर्यमयादचापलबलात् चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयक हृतै वेयं परेष्वस्तिरेति अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वद्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयित प्रस्तावदत्तादरा। एवं भूतमनोज्ञतान वसुधा निष्यन्दसन्दोहनं त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वतां सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकं व्यासिञ्चत्यपि शीतबाष्पविसरैः आनन्दमूर्छोद्भवैः एवं भूततया हि भक्तिविहितो योगः स योगद्वयात् कर्मज्ञानमयाद्भृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरस्मासात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निःश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभा निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिधं तद्धूरेत्यफलं यदौपनिषद ज्ञानोपलभ्यं पुनः त्वत्व्यक्ततया सदुर्ग मतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान् नाचार्य निर्यन्मला बोधे भक्तिपथेऽथवाप्युचितताम् आयान्ति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुर्ब्रह्माख्यमन्ये पुनः चित्ताद्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कदारसामृतझरी निर्मज्ञनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् आक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्वयि विभो सैवास्तु मे त्वत्पदा
ప్రేమ ప్రౌఢిరసాద్రతా ద్రుతతరం వాతాలయాతీశ్వరా.